Om Shri Sai Ram. On this most auspicious Guru Purnima morning, we offer our prayerful salutations to the Sat Guru who has come as our mother, father, friend, guide, nay, our everything to lift us up from the darkness unto light. Swami, you are our life and breath. Life without Sai is a hopeless end, while life with Sai is an endless hope. रहे हैं प्यार को तेरे, तरस रहे हैं प्यार को तेरे, प्यासे दिल ये हमारे, प्यासे दिल ये हमारे, बिन तेरे हैं पतझड़ जैसे, बिन तेरे हैं पतझड़ जैसे, सावन के लम्हे हमारे, साई तुम हमारे प्राण हो, साई तुम हमारे प्राण हो। Righteousness, we worship Thee with rising hope. Oh, how we love Thee, Lord, living God, with deep and purest feelings. Save us, guide us, love us. Refill our hearts with righteousness. We worship Thee with rising hope. Oh, how we love Thee, Lord, living God. साई तुम हमारे प्राण हो, साई
the Supreme Sadguru comes in human form, everything about the form is Shivam, auspicious, Sundaram, beatific, and Shantam, serene. We prayerfully envision this glorious form of Sri Satya Sai and pay our obeisance to the Supreme One. Namo Namo Paratpara Sanatana Namostute. शरीरिणं मकुटलोलकुन्तलं सुकुमारशरीरिणं मकुटलोलकुन्तलं प्रसन्नसुन्दरं हासं सद्गुरुं नमाम्यहं प्रसन्नसुन्दरं हासं सद्गुरुं नमाम्यहम् अगणित गुणानन्दम् आश्रित जनपोषकम् अगणित गुणानन्दम् आश्रित जनपोषकम् अपार करुणाकारं सद्गुरुं नमाम्यहम् अपार करुणाकारं सद्गुरुं नमाम्यहम् नमो नमो परात्परा सनातना नमोस्तुते नमो नमो श्रीवरदा श्रीचरणा नमोस्तुते नमो नमो देव देव साई देव नमोस्तुते चित्त विराजितं विरिञ्चि विष्णुनायकं चित्त विराजितं विरिञ्चि विष्णुनायकं शिवगुरुगुहार्जितं सद्गुरुं नमाम्यहम् शिवगुरुगुहार्जितं सद्गुरुं नमाम्यहम् अमृतवर्षभाषितम् अभयहस्तदायकम् अमृतवर्षभाषितम् अभयहस्तदायकम् अरुणाम्बरधारिणं सद्गुरुं नमाम्यहम् अरुणाम्बरधारिणं सद्गुरुं नमाम्यहम् नमो नमो परात्परा सनातना नमोस्तुते नमो नमो श्रीवरदा श्रीचरणा नमोस्तुते नमो नमो देव देव साई देव नमोस्तुते नटनकान्तरञ्जनं नलिनकान्तिचालनं नटनकान्तरञ्जनं नलिनकान्तिचालनं निगमागमपाण्डित्यं सद्गुरुं नमाम्यहम् निगमागमपाण्डित्यं सद्गुरुं नमाम्यहम् प्रलय सृष्टिकारकं प्रभाकर प्रकाशकं प्रलय सृष्टिकारकं प्रभाकर प्रकाशकं प्रपञ्च सत्यबोधकं सद्गुरुं नमाम्यहम् प्रपञ्च सत्यबोधकं सद्गुरुं नमाम्यहम् नमो नमो परात्परा सनातना नमोस्तुते नमो नमो श्रीवरदा श्रीचरणा नमोस्तुते नमो नमो देव देव साई देव नमोस्तुते शरणागतवत्सलं हृन्नयननिवासिनं शरणागतवत्सलं
अति सुन्दरं स्मरणम् अतिमोहनं श्रवणम् अति सुन्दरं स्मरणम् अतिमोहनं वन्दनं च महापुण्यं प्राप्तुमपि महायोगं वन्दनं च महापुण्यं प्राप्तुमपि महायोगम् नमो नमो परात्परा सनातना नमोऽस्तुते नमो नमो श्रीवरदा श्रीचरणा नमोऽस्तुते नमो नमो देव देव साई देव नमोऽस्तुते नमो नमो देव देव साई देव नमोऽस्तुते नमो नमो देव देव साई देव नमोऽस्तुते. Swami's teachings are profoundly sublime, yet utterly practical for everyone. This composition of Swami's, written decades ago, contains the highest of truths which can be practiced in day-to-day life to experience peace and bliss. O Jiva, let Satya, Dharma, Shanti and Prema be your companions in this journey of life. धर्म शांति प्रेमलतो नित्य जीवन यात्र सागिंचु जीवा सत्य धर्म शांति प्रेमलतो नित्य जीवन यात्र सागिंचु यत्न प्रयत्न मानव धर्ममु जयावजयमुलु दैवादीनमु यत्न प्रयत्नमु मानव धर्ममु जयावजयमुलु दैवादीनमु सत्य धर्ममु शांति प्रेमलतो नित्य जीवन यात्र सागिंचु తోడ భగవంతుని దలచుచు నిత్య ధర్మములు నిర్వర్తించిన భక్తి తోడ భగవంతుని దలచుచు నిత్య ధర్మములు నిర్వర్తించిన అతి జనకునకు రాజయోగమున అందరాని మోక్షంబు పొందరే సత్య ధర్మము శాంతి ప్రేమలతో నిత్య జీవన యాత్ర సాగించు హృదయ భూములు సాగు చేయండి మనసు మడకగా గుణములేయద్దు హృదయ భూములు సాగు చేయండి మనసు మడకగా గుణములేయద్దు వివేకమను చలగోలను తీసి విశాలమగు నీ హృదయమును సత్య ధర్మము శాంతి ప్రేమలతో నిత్య జీవన యాత్ర సాగించు
We sincerely pray that we diligently practice these universal values and redeem our lives. Help us realize that this entire creation shines by your effulgence. These words, melody and beat reverberate by your will, and it is by your grace alone that all pain and suffering are warded off.
lucky are we that our Guru himself taught us how and what to pray. We offer this captivating composition of Swami himself, in which he reveals to us what the Sai Prabhu does to those of us who have surrendered completely to him. He protects those who sing his glories. He makes fearless those who are devoted to him. He releases us from bondages and transforms our lives. పలికితివే గురునాథుడవే గురి చూపితివే గురునాథుడవే గురి చూపితివే Swami says that the Sadguru grants us all that we ask, with the hope that one day we will ask that which he has come to grant. Swami, you have given us everything. We pray that your grace purifies our intellect to finally glimpse your truth, which is nothing but our own truth. When we realize ourselves, we realize this truth as Sada Sat Swarupam Chidananda Kandam
जगद्व्यापकं निर्मलं निर्गुणम्। सत्स्वरूपं चिदानन्दघनं जगत्सम्भवस्थानसंहारहेतुम् स्वभक्तेच्छया मानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथम् भगवद्वान्तविध्वंसमार्ताण्डमीड्यं मनोवापतीतं मुनिर्ध्यानगम्यम् जगद्व्यापकं निर्मलं निर्गुणं त्वां नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथम् भवाम्भोधिमग्नार्पितानां जनानां स्वभादाश्रितानां स्वभक्तप्रियाणां स्वभक्तप्रियाणां समुद्धारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं साईनाथम् सदा निम्बवृक्षस्य मूलाधिवासं सुधाश्राविणं प्रीतमप्यप्रियन्तम् तरुं कल्पवृक्षाधिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथम् सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या सपर्यादिसेवा नृणां कुर्वतां बुद्धिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथम् अनेकाशकालकलीलाविलासं समाविष्कृतेशान भास्वत्रभावं भास्वत्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथम् सतां विश्वमाराममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नमद्भिः जनामोदनं भक्तभद्रं प्रदत्तं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथम् अजन्माद्यमीकम् परं ब्रह्म साक्षात् स्वयं सम्भव